श्री दुर्गा सप्तसती अथ द्वादशोऽध्यायः अथ ध्यानम्। ॐ विद्युद्यामसमप्रभां मृगपते स्कन्धस्थितां भीषणाम् कन्याभिकरबालखेटविलसद्धसिताभिरसेविताम् हस्तैश्चक्रगदासिखेटविशिखां शापं गुणं तर्जनीं बिभ्राणमनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ दिव्युवाच एभिस्तवैः समां नित्यं स्तोष्यति यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयम्। मधुकैटभनसं च महिषासुरघातनं कीर्तयिष्यन्ति तद्वद् वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैवै भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चिद् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवन् तथा त्रिविधमुत्पातं माहात्म्यं शमयन् मम। यत्रैतत्पठ्यते सम्यं नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजायाम् अग्निकारे महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृताम्। प्रतीक्षिष्याम्यहं प्रीत्या वह्नि होमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभा। पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते। नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम। उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च निर्भिर्दृष्टं सुस्वप्नमुपजायते। बालग्रहाभिभूतानां
बालानां शान्तिकारकम् संघातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेवनाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमै प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैर्प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृत् सुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च याश्च परमर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बद्ध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महाडवे पततसु चापि शस्त्रेषु संग्रामे बृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत संकटात् मम प्रभावात् सिंहाद्या दस्यवो भैरिणस्य तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च दिव्या निहते शुम्भे देवरिपौयुधि जगद्विद्वंसिनि तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सायाचिता च विज्ञानं पुष्टारिद्धिं प्रयच्छति व्याप्तं तयैतत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव
लक्ष्मीर्वृद्धि प्रदा गृहे सैवा भावे तथा तथा लक्ष्मीर विनाशायोपजायते सैवा भावे तथा लक्ष्मीर विनाशायोपजायते स्तुता संपूजिता पुष्पैर धूपगंधादिभिः तथा ददाति वित्तं पुत्रां स मतिं धर्मे गतिं शुभां ददाति वित्तं पुत्रां स मतिं धर्मे गतिं शुभां जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये फलस्तुतिर्नामः द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः अथ ध्यानम् ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्ति शिवां भजे ओम ऋषिरुवाच एतद्दे कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद् विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीं आराधिता सैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथ सनराधिपः प्रणिपत्य महाभागं तमृषिं संक्षितव्रतं निर्विणोति ममत्वेन राज्यापहरणेन च जगामः सद्यस्तपसि स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिन संस्थितः स च वैश्यस्तपस्तीपे देवे सूक्तं परं जपन् तौ तस्मिन् पुलिने दिव्या कृत्वा मूर्तिं महीमयीं ॐ अर्हणां चक्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगाता श्रीगुक्षितम् एवं समाराधयतुस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका दिव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्य तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो बभ्रे नृपो राज्यमविभ्रंसन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं बभ्रे निर्विण्डमानसः ममेत्यहमिति प्राज्ञ सङ्गविच्युतिकारकम् दिव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् अत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति
वैश्यवर्य त्वया यश्च परोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिस्तुता। एवं देव्या वरं लभद्वा सुरथ क्षत्रियर्षवः सूर्याज्जन्म समासाद्य सावर्णीर्भविता मनुः। सूर्याज्जन्म समासाद्य सावर्णीर्भविता मनुः। सूर्याज्जन्म समासाद्य सावर्णीर्भविता मनुः। जय जय श्री ओम क्लीं जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्मे। सुरथ वैश्ययोर्वरप्रदानं नाम त्रयोदशोऽध्यायः। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी परम्बा भगवती दुर्गा दिव्यै नमो नमः।